मारीचस्य बुद्धिमत्ता। पूर्वं चन्द्रसेन नामकः महाराजः त्रिपुरदेशम् उत्तमरीत्या परिपालयति स्म। राज्ये नगरप्रदेशेषु ग्रामप्रदेशेषु च अधिकारिणः नियोजयति स्म। 4 वर्षेषु एकवारं तेषां परिवर्तनं करोति स्म च। अन्यच्च अधिकारिणां दोषं यः कोऽपि महाराजं वक्तुम् अवकाशं कल्पितवान् आसीत् सः। त्रिपुराराज्ये अमृतपुरनामकः ग्रामः आसीत्। तस्मिन् ग्रामे सर्वे अक्षरज्ञाः, बुद्धिमन्तः, समर्थाः च आसन्। तत्र लम्बोदर नामकं कञ्चित् अधिकारिणं नियोजितवान् चन्द्रसेनः। लम्बोदरः अतीव अहङ्कारी आसीत्। जनाः सर्वे स्ववचनानुसारम् एव व्यवहरेयुः इति तस्य आशयः आसीत्। अमृतपुरजनाः लम्बोदरस्य एतादृशं व्यवहारं न इष्टवन्तः। अतः ते सर्वे मिलित्वा परस्परं चर्चां कृत्वा स्वनायकत्वेन समबाहुनामकं चितवन्तः। समबाहुः ग्रामस्थानां प्रतिनिधित्वेन लम्बोदरेण सह चर्चां करोति स्म। समबाहुः ग्रामस्थानां नायकः इति कारणतः लम्बोदरः किञ्चित्कालं तस्मिन् गौरवं प्रदर्शितवान्। समबाहुः तु भयं विना वस्तुनिष्ठरूपेण सर्वं लम्बोदरं वदति स्म। एतस्मात् लम्बोदरस्य अहङ्कारस्य आघातः भवति स्म। अतः सः समबाहुं विविधरीत्या पीडयितुम् उद्युक्तः अभवत्। केषाञ्चित् दिनानाम् अनन्तरं लम्बोदरः समबाहुं ग्रामात् निष्कासितवान्। एतं विषयं ज्ञात्वा ग्रामस्थाः सर्वे भवान् एव ग्रामं त्यक्त्वा गच्छतु इति लम्बोदरं सूचितवन्तः। तदा लम्बोदरः सैनिकानां साहाय्यार्थं महाराजं प्रार्थितवान्। वस्तुस्थितिं ज्ञातुं चन्द्रसेनः स्वयमेव अमृतपुरम् आगतवान्। सः प्रवृत्तं सर्वं ज्ञात्वा लम्बोदरम् एव दण्डितवान्। लम्बोदरः भयेन स्वस्य अपराधान् अङ्गीकृत्य इतः परम् उत्तमरीत्या व्यवहरिष्यामि इति महाराजं निवेदितवान्। परन्तु समबाहुः अमृतपुरे लम्बोदरस्य स्थितिं न अङ्गीकृतवान्। लम्बोदरस्य स्थाने अन्यः अधिकारी नियोजनीयः इति सः अनुरोधपूर्वकम् उक्तवान्। तदा महाराजः ग्रामस्थान् उक्तवान्, एकस्मिन् ग्रामे 4 वर्षाणि यावत् एकः अधिकारी कार्यं कुर्यात् एव। लम्बोदरस्य वर्षद्वयं समाप्तम् अस्ति। अतः तस्य अवधेः समाप्तिपर्यन्तं सः एव अधिकारी भवतु इति। तस्य वचनं श्रुत्वा समबाहुः ग्रामस्थानां प्रतिनिधित्वेन, प्रभो, लम्बोदरेण ये अपराधाः कृताः ते अपराधाः अधिकारस्थाने स्थितैः न करणीयाः एव। ग्रामे सर्वे विद्यावन्तः इति कारणतः सर्वं ज्ञातुं शक्ताः। यदि भवान् लम्बोदरं क्षाम्यति तर्हि अन्ये अधिकारिणः अपि अपराधं कुर्वन्तः एव भवन्ति। यावत् भवान् तेषाम् अपराधं ज्ञात्वा क्षमां करोति तावत् पुनः ते अधिकारस्थाने एव कार्यं कुर्वन्तः भवन्ति। अतः भवान् लम्बोदरं स्थानच्युतं करोति चेत् अन्ये अधिकारिणः अपि अपराधं कर्तुं भयम् अनुभवन्ति एव इति उक्तवान्। समबाहोः वचनानि न्याययुक्तानि इति विचिन्त्य महाराजः तत्क्षणे एव लम्बोदरं स्थानात् उच्चाटितवान्।
तस्य स्थाने नूतनाधिकारिणं नियोजयितुं तेन प्रयत्नः कृतः। परन्तु अमृतपुरस्य जनाः दुष्टाः इति लम्बोदरः सर्वत्र अप्रचारं कृतवान्। अतः वस्तुस्थितिम् अज्ञात्वा अन्ये अधिकारिणः अपि तं ग्रामम् आगन्तुं न इष्टवन्तः। एतादृशसन्दर्भे अनन्यगतिकः महाराजः समबाहुम् आहूय उक्तवान्, भवान् ग्रामनायकत्वेन ग्रामस्थैः चितः अस्ति। इदानीं भवान् एव ग्रामाधिकारी भवति चेत् ग्रामस्थानां हितं भविष्यति इति। समबाहुः महाराजस्य वचनम् अनङ्गीकुर्वन्, प्रभो, मां क्षाम्यतु। ग्रामाधिकारिणः अन्याय्यं विरोधुम् अहं प्रजानायकः आसम्। इदानीं यदि अहं ग्रामाधिकारी भविष्यामि तर्हि मां सर्वे स्वार्थी इति ग्रामाधिकारी भवितुम् एव एषः कलहं सृष्टवान् इति च वदेयुः। न केवलं मम, अपि तु ग्रामे कस्यापि स्थानविषये व्यामोहः नास्ति। अतः अस्मान् विहाय अन्यं यं कमपि भवान् नियोजयितुम् अर्हति। अस्मिन् विषये अस्माकं विरोधः नास्ति एव, परन्तु यः कोऽपि अधिकारी भवतु नाम सः नियमविरुद्धं व्यवहरति चेत् वयं विरोधं करिष्यामः इति उक्तवान्। महाराजः समबाहोः निस्वार्थतां दृष्ट्वा अतीव सन्तुष्टः। अनन्तरं सः महाराज्ञ्याः दूरबन्धुं मारीचम् आहूय सूचितवान्, भवन्तम् अमृतपुरस्य ग्रामाधिकारित्वेन नियोजितवान् अस्मि। तत्र समबाहुः नाम ग्रामनायकः अस्ति। तेन सह भवान् समीचीनरीत्या व्यवहरति चेत् भवतः किमपि कष्टं न भवेत् इति। सः मारीचः विद्यावान्, बुद्धिमान्, सामर्थ्यवान् च आसीत्। तस्यापि स्थानव्यामोहः न आसीत्, परन्तु महाराजस्य वचनं निराकर्तुं सः न शक्तवान्। अतः सः ग्रामाधिकारी सन् अमृतपुरं गतवान्। मारीचस्य शासनकाले ग्रामस्य अभिवृद्धिः वेगेन जाता। मारीचः समबाहुः च स्नेहेन व्यवहरतः स्म। एवमेव 3 वर्षाणि अतीतानि। एकदा महाराजः मारीचाय राजधानीम् आगन्तुं वार्तां प्रेषितवान्। यदा मारीचः राजधानीं गतवान् तदा महाराजः तम् उक्तवान्, वर्षानन्तरं भवतः अधिकारावधिः समाप्यते। नूतनग्रामाधिकारिणः चयनं करणीयम् अस्ति। भवान् यं कमपि योग्यं जनं 6 मासाभ्यन्तरे सूचयतु, अन्यथा अहमेव योग्यस्य अधिकारिणः चयनं करिष्यामि इति। तदा मारीचः विनयेन, प्रभो, मम अधिकारावधौ अमृतपुरजनाः सर्वे सुखसन्तोषेण सन्ति। अतः अहमेव पुनः यदि अधिकारी भवेयं तर्हि उत्तमं भवेत् इति भाति मम। तस्य ग्रामस्य ग्रामजनानां च विषये मम अत्यन्तम् अभिमानः अस्ति इति महाराजम् उक्तवान्। एतत् श्रुत्वा चन्द्रसेनः अनङ्गीकारपूर्वकं शिरः चालयन्, केभ्यश्चिद्दिनेभ्यः पूर्वम् अधिकारविषये भवतः व्यामोहः न आसीत्। इदानीं भवान् अधिकारस्थानं त्यक्तुं न इच्छति। एतत् सज्जनस्य लक्षणं न। अधिकारविषये यः नियमः अस्ति तं नियमम् अहं पालयामि इति उक्तवान्। तदा मारीचः, प्रभो, अधिकारे मम तु व्यामोहः नास्ति। यस्य व्यामोहः भवति सः अमृतपुरे जीवनं कर्तुं न शक्नोति। अहम् इच्छामि चेत् पुनः 4 वर्षाणि
तत्रैव कार्यं कर्तुं यथा भवान् सूचयेत् तथा कुर्याम्, परन्तु तथा करणे मम इच्छा नास्ति, अतः भवतः वचनं शिरसा वहामि इति उक्त्वा अमृतपुरं गतवान्। तस्मात् दिनात् मारीचस्य व्यवहारे महत् परिवर्तनं जातम्। सः समबाहोः सर्वेषु कार्येषु दोषान्वेषणं करोति स्म, समबाहुं बहुधा पीडयति स्म च। समबाहुः अपि मारीचस्य विरुद्धं वचनानि वदति स्म। मारीचस्य विषये जनाः यथा क्रोधं प्रकटयेयुः तथा ग्रामस्थान् प्रचोदितवान् सः, परन्तु मारीचः समबाहुं विना अन्यैः ग्रामस्थैः सह उत्तमरीत्या एव व्यवहरति स्म। एतत् सर्वं दृष्ट्वा खिन्नः समबाहुः महाराजं निवेदितवान्। वस्तुस्थितिं ज्ञातुं महाराजः अमृतपुरम् आगतवान्। समबाहुः तम् उक्तवान्, मारीचं स्थानच्युतं करोतु इति। तदा चन्द्रसेनः तं पृष्टवान्, मारीचस्य अपराधः कः इति। अहं ग्रामनायकः अस्मि इति तस्य असूया अस्ति, अतः सः मया सह अनुचितं व्यवहरति इति समबाहुः उक्तवान्। तदा मारीचः उक्तवान्, प्रभो, अहं ग्रामनायकः इति चिन्तयन् समबाहुः अहङ्कारेण व्यवहरति। तस्य व्यवहारानुसारं मया अपि व्यवह्रियते। एतत्तु वैयक्तिकम् अस्ति। अहम् अन्यैः सह अपि एवमेव व्यवहरामि इति यदि सिद्धं भविष्यति तर्हि अनुक्षणम् एव पदवीं त्यक्ष्यामि इति। सर्वं विचार्य चन्द्रसेनः भवन्तौ उभौ अपि सज्जनौ समर्थौ च भवतोः मध्ये भिन्नाभिप्रायः उद्भूतः चेत् तेन अन्येषां यथा कष्टं न भवेत् तथा भवद्भ्याम् एव दूरीकरणीयः इति उभौ अपि उपदिष्टवान्। तदा मारीचः उक्तवान्, उभाभ्याम् अपि दोषः कृतः एव। इतः परं यथा एवं न भवेत् तथा अहं व्यवहरामि इति। समबाहुः अपि एतदेव वचनम् उक्तवान्। अनन्तरं महाराजः मारीचस्य अधिकारावधिं 4 वर्षाणि अधिकं कृत्वा राजधानीं गतवान्। चन्द्रसेनस्य द्वारा सर्वान् विषयान् ज्ञात्वा मन्त्री तं पृष्टवान्, प्रभो, यदा मारीचः अधिकारावधिम् अधिकं करोतु इति प्रार्थितवान् आसीत् तदा भवता न अङ्गीकृतम् आसीत्। तदा मारीचस्य अपराधः कोऽपि न आसीत्। लम्बोदरस्य दोषकारणतः भवान् तं पदच्युतं कृतवान्, परन्तु इदानीं मारीचेन दोषः कृतः चेदपि भवान् तस्य अधिकारावधिं विस्तारितवान्। सः भवतः बन्धुः इत्येतत् एव अत्र कारणं स्यात् वा इति। मन्त्रिणः वचनं श्रुत्वा चन्द्रसेनः हसन् उक्तवान्, लम्बोदरः ग्रामस्थान् पीडयति स्म। सः अधिकारस्य दुरुपयोगं कृतवान्, अतः सः क्षमार्हः न आसीत्। लम्बोदरस्य अपचारकारणतः अमृतपुरग्रामजनाः दुष्टाः इति अन्ये चिन्तितवन्तः, अतः सर्वेऽपि अधिकारिणः तं ग्रामं गन्तुम् अनिच्छां प्रकटयन्ति स्म। मारीचः समर्थः इति कारणतः अनुरोधेन तं तत्र अहम् एव प्रेषितवान्। तत्रत्याः सर्वे अपि तम् इष्टवन्तः च। सः ग्रामस्याभिवृद्धिं कृतवान्। पूर्वं ये यत्र गमनं निराकृतवन्तः आसन् ते अपि इदानीं तं ग्रामं गन्तुं सिद्धाः सन्ति। अतः तस्य कालावधिः न विस्तारणीयः इति मम चिन्तनम् आसीत्। परन्तु मारीचः चतुरः अस्ति। सः वस्तुस्थितिं ज्ञात्वा
बुद्ध्या कलहं सृष्टवान्। अमृतपुरे सर्वेषु विषयेषु भ्रमम् उत्पादितवान्। समबाहुः अपि कुपितः अभवत्। अतः पुनः अधिकारिणः तत्र गन्तुं न इष्टवन्तः। इदानीं मारीचस्य स्पर्धा कोऽपि नास्ति। अतः तस्य अधिकारावधिः अधिकः जातः। अत्र समबाहोः अपि सहकारः स्यात् इति मम संशयः। एतस्मात् मया कश्चन अंशः ज्ञातः यत् ग्रामाधिकारिणः अधिकारावधिः निश्चितः न भवेत्। एषः उचितः नियमः न इति। यः अविवेकी असमर्थः च भवति सः सप्ताहचतुष्टयम् अपि अधिकारं कर्तुं न अर्हति। यः विवेकी समर्थः प्रजाप्रियः च भवति सः आजीवनम् अपि अधिकारपदम् अलङ्कर्तुम् अर्हति इति। तदा मन्त्री, प्रभो, मम संशयः अपगतः। समबाहुमारीचयोः अपेक्षया भवान् एव चतुरः इति मम भाति इति श्लाघनपूर्वकम् उक्तवान्। कथा समाप्ता।